धनुपुराणात् दैवन्यूनाम् इत्येवास्ति अर्थः पन्ने। राजन्यदिप्रबन्धूनां त्रीन् श्रुतिगोचर। राजन्यं स्त्री शूद्र इत्येवं वा स्यात्। अच्छा, राजन्य स्त्री शूद्राणां त्रयीन श्रुति स्त्री शूद्र द्विजबन्धूनां द्विजबन्धूनां त्रयीन श्रुतिगु वा येषां यज्ञोपवीतादिकं न जातं ते द्विजबन्धवः दुर्ब्राह्मण एवं सत्य। दुर्ब्राह्मणानां श्रुति त्रयीन श्रुतिगोचर तेषां कृते पुराणे इतिहास इत्यादीनाम् इत्यादिभ्यः विद्यायाम् अधिकारः तेषाम् उक्तं च उपदेशसाहस्र्याम् अथवा स्मृत्यादिभ्यः लब्धपरमात्मलक्षणः। स्मृतिषु तु नास्ति अनधिकारः कस्यापि वर्तते वा? तत्र कथं स्यात् आचार्य तदर्थमेव निर्माणं शेषे कर्मण्य विरता संसिद्धिं भवति। स्मृतिषु न कस्यापि अनधिकारः, केवलं वेदाध्ययने अक्षरग्रहणे अधिकारः अधिकारानधिकार चिन्ता वर्तते। ननु पुराणादीनां वेदोपमयार्थत्वेन विनियुक्तत्वेपि तेभ्यः स्वातन्त्र्येणापि ब्रह्मप्रतिपत्तिर्भवन्ती नापहनोतुं शक्या। पुराणादीनां वेदोपब्रह्मणार्थत्वेन विनियुक्तत्वेपि तत्र वेदात् वेदे सति एव अर्थस्य ब्रह्मणं भवति इत्येव अत्र योजनीयम्। असदि वेदे वेदार्थस्य ब्रह्मणं न शक्यते। तो वेदस्य तत्र किं नाम अध्ययनं यावत्तु अनिवार्यम्। अन्यथा शूद्रकर्तृकपुराणश्रवणवैफल्यप्रसङ्गात् ये शूद्रकर्तृकपुराणानि अपि सन्ति न च तस्य फलान्तरम् एव विदुर्धर्मव्याधादीनां ब्रह्मनिष्ठतायाः अन्तरादर्शनेन शूद्रकर्तृक नाम शूद्रलिप्यक्षरम् अपि अत्र वर्तते। ये प्राचीनकाले शूद्रेषु केचन अन्यतमाः बौद्धादयः तेऽपि दुर्ब्राह्मणाः अपि मसीजीविनः तेभ्यः अपि बहूनि शास्त्राणि प्रतिलिखितानि, किन्तु तेषाम् अध्ययनं निषिद्धं धर्मशास्त्रे। सूत्रेण कण्ठोक्तं शूद्र इत्यामन्त्रणस्य निर्वाहमोपादयितुम् आशङ्कां दर्शयति। कथमिति एतत् शङ्कोत्तरत्वेन शुगस्येति सूत्रांश विवक्षितमर्थः न जाति अत्र जाति शूद्रत्वम् अत्र न विवेक्ष्यते अस्मिन् प्रकरणविशेषे। किन्तु ब्रह्मज्ञानप्राप्त्या जानश्रुतैः या शुक् सञ्जाता शुक् शोचः सञ्जाता तां दृष्ट्वा रैक्वेण विवहितार्थविषय स्वज्ञानवैभवप्रकटनाय शोचितृत्वयोगेन शूद्र इति आमन्त्रणं कृतम् इति उद्गीकर्तुं युक्तम्। अस्मिन् प्रकरणे हारे त्वा शूद्र इत्यत्र केवलं शोकं शुगस्तदनादरश्रवणात् बुद्धिसन्निहितयोगस्य रूढितो बलवत्वात्। ये रूढ्या तु क्षत्रिये अजातशत्रुः जानश्रुतेः शूद्रत्वं न भवति। तत्र क्षत्रियत्वस्य बलवत्वात्, किन्तु बुद्धिसन्निहितयोगः भवति तस्य अज्ञानात्। तरति शोकम् आत्मवित् यतो हि अहम् अनात्मवित् अतएव अहं भगवान् शोचामि। एवं नारदोक्त्या तत्र रूढि अर्थस्य बलवत्वात् ज्ञानवैभव तत्र रूढि अर्थस्य बलवत्वात् अस्य प्रकरणस्य शूद्रस्य अनधिकारे नास्ति प्रयोजनं नास्ति तात्पर्यम् इति ऊहनीयम्। राज्ञः स्वोपदेक्ष्यमाणविद्यायां श्रद्धातिशयसम्पादनार्थत्वेन च विकृतोपयुक्तत्वाच्च इति भावः। तो स्वज्ञानवैभवप्रकरणात् प्रथममामन्त्रणे राज्ञो अधिकदक्षिणाः सम्पादनार्थत्वेन द्वितीयामन्त्रणे प्रथमे तत्र अश्वतर्याः गोः हिरण्यादीनि आभरणानि न जाने किं किं परिचय स्व कन्यामविदातुम् उद्यतः ननु जानश्रुतेः शुगसञ्जातः। श्रद्धातिशय द्वितीयमन्त्रणे राज्ञः सोपदेक्षमाणविद्यायां श्रद्धातिशयसम्पादनार्थत्वेन राज्ञाः आत्मार्थं पृथिवीं त्यजेत् आत्मार्थं सर्वं त्यजेत्। ये श्लोकः किं वर्तते भविभट्टजी? पुत्रा
पुत्रात् वित्तं, वित्तात् पुत्रात् वित्तात् पुत्रं, पुत्रात् प्राणः, पुत्रात् शरीरं, शरीरात् प्राणः, प्राणात् इन्द्रियाणि, इन्द्रियात् तत्सर्वात्मा सर्वान्ते आत्मा भवति। आत्मार्थं सर्वं त्यजेत्। तो आत्मार्थं सर्वं त्यजेत् इति रीत्या स तु जानश्रुतिः राजा जानश्रुतिः सर्वं दातुम् उद्यतः। तो तेन श्रद्धातिशयसम्पादनार्थम् अर्थत्वेन च प्रकृतोपयुक्तत्वात् इति भावः। तो तत्र उक्तम् एकः भागवते गीतासु अपि वर्तते। गीतासु प्रहसन्निव भारत इवकारेण हास उपहास क्रीडादिकम् उत्तमनायकानाम् अननुरूपम् उत्तमनायक अननुरूप तो प्रहसन्निव यद्वया प्रहसन्निव भारत तत्र प्रहसन्निव इवकारेण तत्र भगवतः आप्तत्वे शङ्का निवारिता। प्रहसन् नाम शिष्यस्य अपकर्षसूचनाय एतावता त्वयं प्रज्ञावादांश्च भाषसे किम् अस्य पूर्वार्धं किं वर्तते गतासु न गतासु शब्दाच्य स्वचस्तुं प्रज्ञा च भासते। अस्य पूर्वं भगवता यत् प्रोक्तं प्रहसन्निव शिष्ये लज्जा उत्पादनाय प्रहसन्निव तस्य अज्ञानम् उपहसि अशोचान् अन्वशोचस्त्वम् इति इत्येव परिहासविषयः। अनेनैव अशोच्यान् अन्वशोचः त्वम् अन्वशोचः तेनैव त्वं हास्यास्पदत्वं प्राप्तः। किन्तु प्रज्ञावादाश्च भाषये अनेन भूय एव उपहास्यास्पदत्वं तव। एवं शिष्येषु लज्जा उत्पादनाय ज्ञानेषु श्रद्धापनाय ज्ञाने श्रद्धापनाय तद्भवति शुग इत्यादि अनादरश्रवणम्। इहापि ननु जानश्रुतेः शुक संजाता इति केन प्रमाणेन बुध्यते यां दृष्ट्वा रैक्वः शूद्र इति आमन्त्रितवान् तत्र कर्तव्यते। इत्याशंका परिहारत्वेन तदनादरे इत्यादि शुगस्य इति हंसोक्त अनादरवाक्यश्रवणेन कारणेन तदैवाचार्य संजाता इति तदानादरश्रवणात् ब्रह्मविद्या कैवल्येन स्वात्मानं प्रति हंसोक्त अनादरवाक्यश्रवणात् तदैव आचार्यं प्रति आद्रवणात् सूच्यते। हि हेतौ यतः शूद्र इत्यादि मंत्राणाम् इति मंत्रणं न जाति योगेन ततः शूद्रस्य ब्रह्मोपासनं नास्ति इति नास्ति। तत्र शूद्र इत्यादि मंत्रेण नास्ति इति स्पष्टं भवति न भवि यतः क्षत्रियन् राजा अनेन सुयुगवा रैग्वेण शूद्र इति पदेन सम्बोधितः। शूद्र इति पदेन सम्बोधिते सत्यपि तस्मै ब्रह्मविद्यां प्रयच्छति। रैग्वेन संवर्गविद्या अस्मै दत्तं। संवर्गविद्यायाः शूद्र इति उक्ते सत्यपि यतो हि ब्रह्मविद्यां ददाति अनेन शूद्रस्यापि ब्रह्मविद्यायाम् अधिकारः भवति इति न सिद्ध्यते। किन्तु तत्र अस्मिन् प्रसङ्गे अनादरश्रवणात् सोऽहं भगवो तत्र शुगः तदनादरश्रवणात् अनादरात् यतो हि असौ शोचमानः शोचति अत एव तस्मै शूद्र इति अनादराय एव प्रोक्तम्। अनेनैव शूद्रस्य ब्रह्मोपासनं न सिद्ध्यते। किञ्चित् शिवार्कमणिदीपिकाम् आलोच्य तदनन्तरं विरमिष्यामः। अध्ययनाभावः तत्र एकं प्रयोजनं ननु वेदान्तेषु इव पुराणे इतिहासेषु उपास्यस्य ब्रह्मणः तद्गुणानां च वेदान्तानुसारेणैव तत्र प्रपञ्चेन प्रतिपादनं दृश्यते। तज्जन्यं ज्ञानम् उपासनांगं यदि न स्यात् तेषु तत्प्रतिपादनं व्यर्थमेव स्यात्।
अतएव उदाहरणम् अस्माभिः वेद्यदृष्टाद् वेदो ननु पुराणादीनां वेदोपब्रह्मणार्थत्वेन विनियुक्तत्वेपि तेभ्यः स्वातन्त्र्येणापि ब्रह्मप्रतिपत्तिर्न भवति इति नापहनोतुं शक्यः। केचित् पुराणादिभ्यः एव ज्ञानं प्राप्तम् इति न। वैदिके प्रतिबद्धस्य पुराणादिभ्यः सति वेदे तत्र गुरुपारम्पर्येणैव अस्य मन्त्रस्य यथा अस्य उदाहरणं गायत्री मन्त्र गायत्री तत्र उपनयन पूर्वं व्रतबन्धानन्तरं गायत्री उपदिश्यते ब्रह्मोपदेशः दृश्यते तदनन्तरं भवति तो यदि कस्यचित् नास्ति संस्कारपरामर्शात् तस्मै सर्वचैतन्यरूपां ताम् आद्यां विद्यां च धीमहि बुद्धिं यानां प्रचोदयात्। तत्र फलसामान्यात् नास्ति फले काचित् विप्रतिपत्तिः। तो ये असंस्कृतानां कृते योषितादीनां कृते अपि ये किं देवी गायत्री ये देवी पुराणस्य देवी भागवतस्य प्रथमः श्लोकः वर्तते अस्यैव गायत्री इति बुद्ध्या उपासना क्रियते। अन्यथा शूद्रकर्तृकपुराणश्रवणवैफल्यप्रसङ्गात् शूद्राणाम् अच्छा अत्र शूद्रस्य विद्यानधिकारम् उपपाद्य सूत्रेण कण्ठोक्तं शूद्र इति आमन्त्रणस्य कण्ठीरवेण धारयित्वा शूद्र इति निर्वाहम् उपपादयितुम् आशङ्कां दर्शति कथम् इति एतत् शङ्कोत्तरत्वेन शुगस्य इति सूत्रांशविवक्षितम् अर्थम् आह न जातीति। यद्यपि शूद्रशब्दस्य जातौ रूढी तथाप्यत्र ब्रह्म एका ये जातिव्यवस्थायाम् एकः विलक्षणः कश्चित् सङ्ग्रहश्लोकः वर्तते ब्राह्मणेषु अपि शूद्रत्वं कल्प्यते। सर्वजघन्यतराः भवन्ति ब्रह्मचाण्डालाः तेभ्यः उत्कृष्टा ब्रह्मशूद्रा तदनन्तरं भवति ब्रह्मक्षत्राः ब्रह्मवैश्य ब्रह्मक्षत्र ब्रह्म ब्रह्मब्रह्म ब्रह्मदेवा ब्रह्मर्षयः ब्रह्ममनुष्या ब्रह्मर्षयः ब्रह्मदेव एवं ब्राह्मणेषु एव कोटयः सन्ति तेषु ब्रह्मक्षत्रियः भङ्ग्याशूद्रे क्षत्रियादिषु अपि ब्रह्मशूद्र ये क्षत्रियोचितं यत् क्षत्रियेभ्यः यावत् ज्ञातव्यं तावत् ये न जानन्ति ते भविष्यन्ति ब्रह्म क्षत्रशूद्राः। नुञ्जानुषतेः शुकसञ्जाता इति केन प्रमाणेन बोध्यते यां दृष्ट्वा रैक्वः शूद्र इति आमन्त्रितवान् तत् कल्प्यते इत्याशङ्का परिहारत्वेन तदनादरे जानश्रुतिः तस्य शोकः कथं जातः तस्य अनादरे शुग इति शुगस्तदनादरश्रवणात् इति व्याचष्टे हंसोक्त अनादरवाक्यश्रवणेन कारणेन तदैव आचार्यद्रवणेन कार्येण शुगस्य सञ्जाता अस्ति इति ज्ञाप्यते। अतः शूद्र इत्यामन्त्रणं न रूढ्य किन्तु शोचितृत्वयोगेनैव इत्यर्थः। गौणरीत्या सिंहो माणवकः इत्यादिवत् गौणरीत्या अत्र जानश्रुतेः शूद्रत्वं न तु मुख्यत्वं न तु रूढ्या ननु शोचति इत्यर्थे शूद्रशब्दस्य व्युत्पत्तिप्रकरणप्रक्रियया न दृश्यते नापि उणादिप्रक्रिया। शूद्रशब्दस्य व्युत्पत्तिः व्याकरणप्रक्रियया न दृश्यते नापि उणादिप्रक्रिया। ये व्याकरणप्रक्रिया उणादिप्रक्रियातः भिन्नम् एव स्वीकृतम्। उणादिसूत्रे हि स्थायी तंचि वंचि शकी क्षिपि क्षुदि सृपि इत्यादि सूत्रतः उरक प्रत्यये अनुवर्तमाने शतेरश्चेति इति सूत्रेण षटशातने इति धातोः रग प्रत्ययेन धातोः अकारस्य ऊकारादेशेन शूद्रशब्दो निष्पादितः। व्याकरण प्रक्रिया न दृश्यते केवलम् उणादिभ्यः उणादित्वात् स्थायी तंचि वंचि शकी क्षिपि क्षुदि सृपि अस्मिन् सूत्रे रग प्रत्ययेन शतेरश्चेति सूत्रेण षडशातने इति धातोः
रग प्रत्ययेन धातोः अकारः भवति उकारादेशेन च शूद्रः शब्दो निष्पादितः न च शुचि दलिर्क शोचः शुचिदलिर्क शोच इति धातोः औणादिक प्रत्ययेन शूद्रशब्दस्य कथञ्चित् निष्पत्ति संभवेपि ततस्तस्य न यौगिकनिर्वाणं न यौगिकत्वनिर्वाहः औणादयो अभ्युत्पन्नानि प्रातिपदिकानि उणादयः अभ्युत्पन्नानि प्रातिपदिकानि इत्यतः क्रिक क्रिक क्रिकमिक क्रिक क्री कमी कंस कुंभ पात्र कुशा कर्णीषु कर्णी कर्णीषु अनव्ययस्य अव्ययव्यतिरिक्तेषु एषु क्री कमी कंस कुंभ पात्र कुशा कर्णी इत्यादिषु भवति कमी ग्रहणे कमेरौणादिक औणादिक सप्रत्ययान्तस्य कंसपदस्य ग्रहणेन सर्वेषां नाम्नाम् उणादिप्रत्ययैः पदान्तानां कृतद्धितसूत्रेण प्रातिपदिकसंज्ञासिद्धिसंवरेऽपि अर्थवत् सूत्रप्रणयनेन च ज्ञापितत्वाद् इति चेत् अत्राहो अत रुजन्द्रावयति इत्यर्थे रुद्रशब्दस्यैव शोचति इत्यर्थे शूद्रशब्दस्य नैरुक्तिकप्रत्यया सिद्धिः यद्यपि रुजं द्रावयति इति रुद्रः रोदयति इति रुद्रः रुदति इति रुद्रः रुजशब्दस्य तत्र ब्राह्मणादिषु बहुविधा विप्रत्ययाः सन्ति किन्तु व्याकरणदृष्ट्या उणादित्वात् उणादि प्रक्रियया औणादिकप्रत्ययान्तस्य उणादि प्रक्रियया अस्य अर्थः यद्यपि निष्पद्यते किन्तु तत्र षट् शातने इति धातोः एव अत्र शूद्रपदं किं निष्पाद्यते तो एवं शूद्रपदस्य कंसपदस्य ग्रहणेन किं रुद्रादिवत् रोचति इत्यर्थे शूद्रशब्दस्य नैरुक्तप्रत्यया सिद्धिः भवति अर्थात् अस्य वैयाकरणरीत्या और औणादिप्रत्ययापि अस्य शूद्र इति पदस्य सिद्धिर्न भवति स्थायी तंजी इत्यादि रग प्रकरणे अमीम्योर दीर्घश्चेति सूत्रादनन्तरं शुचेर्दश्च इति सूत्रान्तरपाठं कल्पयन्तः तेन शुचे चकारस्य दकारेण रग प्रत्ययेन पूर्वसूत्रानुवृत्तेन धातोः उकारस्य दीर्घादेशेन शूद्रशब्दनिष्पत्तिं मन्यन्ते अत्र ननु हंसवाक्यश्रवणैरैकोपसर्पणाभ्यां जानश्रुतेः शोकसूच्यत इत्युक्तम् अयुक्तं हंसवाकस्य तत्र तस्य भल्लाक्ष हुई भल्लाक्ष इत्यादि अस्मिन् कथायां हंसश्रवणेन तस्य रैक्वः शोकसंविघ्नः जातः यतोहि तत्र भवति एव राजसु स्पर्धालवः भवन्ति एव राजानः स्पर्धा तिरस्कारकरि प्रमादराजसु बहु अतिशेरति अत एव कस्यचित् एकिं नाम रैक्वः सुयुग्वा रैक्वस्य प्रशंसां श्रुत्वा स तु शोकसंविघ्नः तत् शोकसंविघ्नः सन् तत् तत्र सम्प्राप्तः विद्याम् अधिगन्तुकामः तेनैव स तु पुरा अनादृतः इदाग्रेष्वाद्येष ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदोपाय शिवाय परमात्मने ओम नमः शिवाय सततम पंचकृत्य विदायिने चिदानंद घनस्वात्मा परमार्थावभास अनम्यन्ते तामे हरि